ओं नमो भगवते श्रीरमणाय। ओं श्री गणपतिमुनिने नमः। ओं श्री उमाये नमः। उमासहस्रं नवमं शतकं त्रयस्त्रिंशस्तवकः जपो योगोत्पणं च वंशस्थावृत्तम्। सुधां किरन्तोऽखिलतापहारिणीं तमोहरन्तः पटलेन रुचिषां श्रियं दिशन्तो दिशि दिश्य संशयां जयन्ति शीताद्रिसुतास्मिताङ्कुराः। कृपाकटाक्षस्तवकेन वाप्यते महेशशुद्धान्तपुरन्ध्रिकर्मणा निरन्तरं मन्त्रजपेन वामतेर्विशोधनेनोत मनोर्पणेन वा। विशोधना देवि मतिः प्रगृह्यसे मनोर्पणेनेश वधुः प्रसीदसि। जपेन मन्त्रस्य शुभस्य बद्धसे जगत्त्रयी धात्री कलेबरान्तरे। मनः प्रतापस्य भवत्य संशयं प्रवर्धनं वैदिकमन्त्रचिन्तनं प्रशस्यते प्राणमहः प्रदीपने दयान्विते तान्त्रिकमन्त्रसेविता। तवाम्बिके तान्त्रिकमन्त्रमुत्तमं स्तवातिगं यः कनकाङ्गिसेवते विचित्रयन्त्रादिवैद्युतं महस्ततो विनिर्यद्भुवनम्बिकाहते। न तस्य चेतो विकृतेर्वशे भुवे न तस्य दृष्टिर्विषयैर्विकृष्यते न तस्य रोगैरपकृष्यते वपुः सवित्रे अस्ते भजते महामनुम्। स्मरन्ति मायां गगनाग्निशान्तिभिर्स्नहाच्छभासा सहिताभिरम्बिके तथा रसज्ञां द्रुहिणाग्निशान्तिभिर्भणन्ति दोग्ध्रीं तु खपष्ठबिन्दुभिः। अभण्यदाद्या भुवनेश्वरी बुधैरनन्तरा मातरगादिकालिका प्रचण्डचण्डी परिकीर्तिता परा त्रयोऽप्यमीते मनवो महाफलाः। उपाधिभूतं शुचिनाभसं रजो दधाति साक्षात् भुवनेश्वरी पदं तदाश्रया व्यापकशक्तिरद्भुता मनस्विनी काचन कालिकेरिता। अमर्त्यसाम्राज्यभृतः प्रवर्तिका विशाललोकत्रयरङ्गनर्तिका पराक्रमाणामधिनायिकोच्यते प्रचण्डचण्डीति कला सवित्रिते। स्मरन्मनुरोदिति भक्तिमांस्तव प्रगृह्य पादं मुनिरम्बलम्बते फलं चिराय प्रथमः समाप्नुयात् परोमरन्दं पद एव विन्दति। पदं तवान्विष्टमनेकदा मुदा हृदन्तरे स्पृष्टमिवेदमम्बिके पलायते दोहमनन्तरं शुचा परात्परे रोदिमि मन्त्रशब्दतः। भणन्ति सन्तो मरुतां सवित्रिते महामनुं तत्पदभास्करातपं ततो हि मूलात् स्वर एष निर्गता स्तपत्यमौघं जरयन्महोमयः। सवित्रि साक्षाच्चरणस्य ते प्रभां विधारयं सज्जनिमूलमार्गणे मुहुर्मुहुः सोऽहमजे धृतोद्यमः पठामहर्षि रमणो बभाणयम्। अहं वदार्थो यदि चिल्लता तथा किमेष दोग्ध्रीमनुभावतो परः। अहं यदि प्राणनिनादवैखरी न कूच आख्यातुमसेति शक्यते। परे तु यां चेतनशक्तिमामनः
न्यभानि सा कुण्डलिनीति तान्त्रिकैः विलक्षणानामचमत्कृतिर्जडान् प्रतारयत्यागमसारदूरगान् भवत्यखण्डानुभवप्रबोधिना मतीव सूक्ष्मानुभवश्च योगिनां करं गताः सर्वविधाश्च शेरते महेश्वरी मन्त्रपरस्य सिद्धयः सहस्रसङ्ख्यानि जनुं शिवा मम प्रियाणि भक्तिस्तव चेद्भवे भवे तव स्मृतिं चेद्गलयेन्न सम्मदं करोति मोक्षोऽपि ममेश वल्लभे विनैव दृष्टिं यदि सत्प्रशिष्यते न सत्तयार्थः फलनीयताया इदं तु सत्किन्मसतो विशिष्यते न तातमुक्तोपलयोस्तथाभिधा शुचां निवृत्तिर्यदि मुक्तिरिष्यते सुखप्रवृत्तिर्यदि नात्र विद्यते सदैव चेत्तत्र मतिर्न भासते जडं विमुक्ताद्वचसैव भिद्यते मतिः पराची व्यवहारकारणं भवेत् प्रतीची परमार्थसम्पदि उभौ दिशो यस्य मतिर्विगाहते पदा च मूर्ध्ना च ससिद्ध इष्यते दृढं पदं यस्य मतिः सदान्तरे स नाधियोग्रेण बहिश्चरन्नपि सवित्रिमग्नस्त्वयि सम्प्रकीर्त्यते न तस्य भीषञ्चरतोऽपि संसृतेः विचिन्तने चिन्तनशक्तिमद्भुतां विलोकने लोकनशक्तिमुज्ज्वलां प्रभाषणे भाषणशक्तिमुत्तमां निभालयं स्वां विषयेन जीयते विलोकमानस्य विलोकनं कवे द्विलोक्यमानेषु विहाय सक्ततां विलोचने सन्निहिता निरन्तरं विधूतभीतिर्विबुधस्तुता शिवा अयं भयानां परिमार्जकः सतां समस्तपापौपेघनिवारणक्षमः मनोज्ञवंशस्थगणो गणेशितुर्मनो महेशाब्जदृशोऽधिनोत्वलम् त्रयस्त्रिंशस्तवकं समा